श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। अष्टाविंशः सर्गः। अष्टाविंशः सर्गः। उद्बन्धनव्यवसायः। उद्बन्धनव्यवसायः। स राक्षसेन्द्रस्य वचो निशम्य। स राक्षसेन्द्रस्य वचो निशम्य। तद्रावणस्य प्रियमप्रियार्ता। तद्रावणस्य प्रियमप्रियार्ता। सा राक्षसेन्द्रस्य वचो निशम्य। सा राक्षसेन्द्रस्य वचो निशम्य। तद्रावणस्य प्रियमप्रियार्ता। तद्रावणस्य प्रियमप्रियार्ता। सीता वितत्रास यथा वनान्ते। सीता वितत्रास यथा वनान्ते। सिंहाभिपन्ना गजराजकन्या। सिंहाभिपन्ना गजराजकन्या। सीता वितत्रास यथा वनान्ते। सीता वितत्रास यथा वनान्ते। सिंहाभिपन्ना गजराजकन्या। सिंहाभिपन्ना गजराजकन्या। सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्य प्रियमप्रियार्ता। सीता वितत्रास यथा वनान्ते। सिंहाभिपन्ना गजराजकन्या। सा राक्षसी मध्यगता च भीरुः। सा राक्षसी मध्यगता च भीरुः। वाग्भिर्भृशं रावणतर्जिता च। वाग्भिर्भृशं रावणतर्जिता च। सा राक्षसी मध्यगता च भीरुः। सा राक्षसी मध्यगता च भीरुः। वाग्भिर्भृशं रावणतर्जिता च। वाग्भिर्भृशं रावणतर्जिता च। कान्तारमध्ये विजने विसृष्टा। कान्तारमध्ये विजने विसृष्टा। बालेव कन्या विललाप सीता। बालेव कन्या विललाप सीता। कान्तारमध्ये विजने विसृष्टा। कान्तारमध्ये विजने विसृष्टा। बालेव कन्या विललाप सीता। बालेव कन्या विललाप सीता। सा राक्षसी मध्यगता च भीरुः। वाग्भिर्भृशं रावणतर्जिता च। कान्तारमध्ये विजने विसृष्टा। बालेव कन्या विललाप सीता। सत्यं वदेदं प्रवदन्ति लोके। सत्यं वदेदं प्रवदन्ति लोके। नाकालमृत्युर्भवतीति सन्तः। नाकालमृत्युर्भवतीति सन्तः। सत्यं वदेदं प्रवदन्ति लोके। सत्यं वदेदं प्रवदन्ति लोके। नाकालमृत्युर्भवतीति सन्तः। नाकालमृत्युर्भवतीति सन्तः। यत्राहमेवं परिभत्स्यमाना। यत्राहमेवं परिभत्स्यमाना। जीवामि किञ्चित् क्षणमप्यपुण्या। जीवामि किञ्चित् क्षणमप्यपुण्या। यत्राहमेवं परिभत्स्यमाना। यत्राहमेवं परिभत्स्यमाना। जीवामि किञ्चित् क्षणमप्यपुण्या। जीवामि किञ्चित् क्षणमप्यपुण्या। सत्यं वदेदं प्रवदन्ति लोके। नाकालमृत्युर्भवतीति सन्तः। यत्राहमेवं परिभत्स्यमाना। जीवामि किञ्चित् क्षणमप्यपुण्या। सुखाद्विहीनं बहुदुःखपूर्णम्। सुखाद्विहीनं बहुदुःखपूर्णम्। इदं तु नूनं हृदयं स्थिरं मे। इदं तु नूनं हृदयं स्थिरं मे। सुखाद्विहीनं बहुदुःखपूर्णम्। सुखाद्विहीनं बहु बहुदुःखपूर्णम्। इदं तु नूनं हृदयं स्थिरं मे। इदं तु नूनं हृदयं स्थिरं मे। विदीर्यते यन्न सहस्रधाद्या। विदीर्यते यन्न सहस्रधाद्या। वज्राहतं शृङ्गमिवाचलस्य। वज्राहतं शृङ्गमिवाचलस्य। विदीर्यते यन्न सहस्रधाद्या। विदीर्यते यन्न सहस्रधाद्या। वज्राहतं शृङ्गमिवाचलस्य। वज्राहतं शृङ्गमिवाचलस्य। सुखाद्विहीनं बहुदुःखपूर्णम्। इदं तु नूनं हृदयं स्थिरं मे। विदीर्यते यन्न सहस्रधाद्य। वज्राहतं शृङ्गमिवाचलस्य। नैवास्ति दोषो मम नूनमत्र। नैवास्ति दोषो मम नूनमत्र। वध्याहमस्य प्रियदर्शनस्य। वध्याहमस्य प्रियदर्शनस्य। नैवास्ति दोषो मम नूनमत्र। नैवास्ति दोषो मम नूनमत्र। वध्याहमस्य प्रियदर्शनस्य। वध्याहमस्य प्रियदर्शनस्य। भावं न चास्याहमनुप्रदातुम्। भावं न चास्याहमनुप्रदातुम्। अलं द्विजो मन्त्रमिवाद्विजाय। अलं द्विजो मन्त्रमिवाद्विजाय। भावं न चास्याहमनुप्रदातुम्। भावं न चास्याहमनुप्रदातुम्। अलं द्विजो मन्त्रमिवाद्विजाय। अलं द्विजो मन्त्रमिवाद्विजाय। नैवास्ति दोषो मम नूनमत्र। वध्याहमस्य प्रियदर्शनस्य। भावं न चास्याहमनुप्रदातुम्। अलं द्विजो मन्त्रमिवाद्विजाय। नूनं ममाङ्गान्यचिरादनार्यः। नूनं ममाङ्गान्यचिरादनार्यः। शस्त्रैचितैश्चैत्स्यति राक्षसेन्द्रः। शस्त्रैचितैश्चैत्स्यति राक्षसेन्द्रः। नूनं ममाङ्गान्यचिरादनार्यः। नूनं ममाङ्गान्यचिरादनार्यः। शस्त्रैषितैश्चैत्स्यति राक्षसेन्द्रः। शस्त्रैषितैश्चैत्स्यति राक्षसेन्द्रः। तस्मिन्न नागच्छति लोकनाथे। तस्मिन्न नागच्छति लोकनाथे। गर्भस्थजन्तोरिव शल्यकृन्तः। गर्भस्थजन्तोरिव शल्यकृन्तः। तस्मिन्न नागच्छति लोकनाथे। तस्मिन्न नागच्छति लोकनाथे। गर्भस्थजन्तोरिव शल्यकृन्तः। गर्भस्थजन्तोरिव शल्यकृन्तः। नूनं ममाङ्गान्यचिरादनार्यः। शस्त्रैषितैश्चेत्स्यति राक्षसेन्द्रः। तस्मिन्न नागच्छति लोकनाथे। गर्भस्थजन्तोरिव शल्यकृन्तः। दुःखं बतेदं मम दुःखिताय। दुःखं बतेदं मम दुःखिताय। मासौ चिरायाधिगमिष्यतो द्वौ। मासौ चिरायाधिगमिष्यतो द्वौ। दुःखं बतेदं मम दुःखिताय। दुःखं बतेदं मम दुःखिताय। मासौ चिरायाधिगमिष्यतो द्वौ। मासौ चिरायाधिगमिष्यतो द्वौ। बद्धस्य वध्यस्य तथा निशान्ते। बद्धस्य वध्यस्य तथा निशान्ते। राजोपरोधादिवतस्करस्य। राजोपरोधादिवतस्करस्य। बद्धस्य वद्धस्य तथा निशान्ते। बद्धस्य वध्यस्य तथा निशान्ते। राजोपरोधादिवतस्करस्य। राजोपरोधादिवतस्करस्य। दुःखं वदेदं मम दुःखिताय। मासौ चिरायाधिगमिष्यतो द्वौ। बद्धस्य वध्यस्य तथा निशान्ते। राजोपरोधादिवतस्करस्य। हा राम हा लक्ष्मण हा सुमित्रे। हा राम हा लक्ष्मण हा सुमित्रे। हा राम मातः सह मे जनन्या। हा राम मातः सह मे जनन्या। हा राम हा लक्ष्मण हा सुमित्रे। हा राम हा लक्ष्मण हा सुमित्रे। हा राम मातः मातः सह मे जनन्या। हा राम मातः सह मे जनन्या। एषा विपद्याम्यहमल्पभाग्या। एषा विपद्याम्यहमल्पभाग्या। महार्णवे नौरिव मूढवाता। महार्णवे नौरिव मूढवाता। एषा विपद्याम्यहमल्पभाग्या। एषा विपद्याम्यहमल्पभाग्या। महार्णवे नौरिव मूढवाता। महार्णवे नौरिव मूढवाता। हा राम हा लक्ष्मण हा सुमित्रे। हा राम मातः सह मे जनन्या। एषा विपद्याम्यहमल्पभाग्या। महार्णवे नौरिव मूढवाता। तरस्विनौ धारयता मृगस्य। तरस्विनौ धारयता मृगस्य। सत्त्वेन रूपं मनुजेन्द्रपुत्रौ। सत्त्वेन रूपं मनुजेन्द्रपुत्रौ। तरस्विनौ धारयता मृगस्य। तरस्विनौ धारयता मृगस्य। सत्त्वेन रूपं मनुजेन्द्रपुत्रौ। सत्त्वेन रूपं मनुजेन्द्रपुत्रौ। नूनं विशस्तौ मम कारणात्तौ। नूनं विशस्तौ मम कारणात्तौ। सिंहर्षभौ द्वाविव वैद्युतेन। सिंहर्षभौ द्वाविव वैद्युतेन। नूनं विशस्तौ मम कारणात्तौ। नूनं विशस्तौ मम कारणात्तौ। सिंहर्षभौ द्वाविव वैद्युतेन। सिंहर्षभौ द्वाविव वैद्युतेन। तरस्विनौ धारयता मृगस्य। सत्त्वेन रूपं मनुजेन्द्रपुत्रौ। नूनं विशस्तौ मम कारणात्तौ। सिंहर्षभौ द्वाविव वैद्युतेन। नूनं सकालो मृगरूपधारी। नूनं सकालो मृगरूपधारी। मामल्पभाग्यां लुलुभे तदानीं। मामल्पभाग्यां लुलुभे तदानीं। नूनं सकालो मृगरूपधारी। नूनं सकालो मृगरूपधारी। मामल्पभाग्यां लुलुभे तदानीं। मामल्पभाग्यां लुलुभे तदानीं। यत्रार्यपुत्रं विससर्ज मूढा। यत्रार्यपुत्रं विससर्ज मूढा। रामानुजं लक्ष्मणपूर्वजं च। रामानुजं लक्ष्मणपूर्वजं च। यत्रार्यपुत्रं विससर्ज मूढा। यत्रार्यपुत्रं विससर्ज मूढा। रामानुजं लक्ष्मणपूर्वजं च। रामानुजं लक्ष्मणपूर्वजं च। नूनं सकालो मृगरूपधारी। मामल्पभाग्यां लुलुभे तदानीं। यत्रार्यपुत्रं विससर्ज मूढा। रामानुजं लक्ष्मणपूर्वजं च। हा राम सत्यव्रत दीर्घबाहो। हा राम सत्यव्रत दीर्घबाहो। हा पूर्णचन्द्र प्रतिमानवक्त्र। हा पूर्णचन्द्र प्रतिमानवक्त्र। हा राम सत्यव्रत दीर्घबाहो। हा राम सत्यव्रत दीर्घबाहो। हा पूर्णचन्द्र प्रतिमानवक्त्र। हा पूर्णचन्द्र प्रतिमानवक्त्र। हा जीवलोकस्य हितप्रियश्च। हा जीवलोकस्य हितप्रियश्च। वध्यां न मां वेत्सि हि राक्षसानां। वध्यां न मां वेत्सि हि राक्षसानां। हा जीवलोकस्य हितप्रियश्च। हा जीवलोकस्य हितप्रियश्च। वध्यां न मां वेत्सि हि राक्षसानां। वध्यां न मां वेत्सि हि राक्षसानां। हा राम सत्यव्रत दीर्घबाहो। हा पूर्णचन्द्र प्रतिमानवक्त्र। हा जीवलोकस्य हितप्रियश्च। वध्यां न मां वेत्सि हि राक्षसानाम्। अनन्यदेवत्वमियं क्षमा च। अनन्यदेवत्वमियं क्षमा च। भूमौ च शय्या नियमश्च धर्मे। भूमौ च शय्या नियमश्च धर्मे। अनन्यदेवत्वमियं क्षमा च। अनन्यदेवत्वमियं क्षमा च। भूमौ च शय्या नियमश्च धर्मे। भूमौ च शय्या नियमश्च धर्मश्च धर्मे। पतिव्रता त्वं विफलं ममेदम्। पतिव्रता त्वं विफलं ममेदम्। कृतं कृतघ्ने शिवमानुषाणाम्। कृतं कृतघ्ने शिवमानुषाणाम्। पतिव्रता त्वं विफलं ममेदम्। पतिव्रता त्वं विफलं ममेदम्। कृतं कृतघ्ने शिवमानुषाणाम्। कृतं कृतघ्ने शिवमानुषाणाम्। अनन्यदेवत्वमियं क्षमा च भूमौ च शय्या नियमश्च धर्मे। पतिव्रता त्वं विफलं ममेदम्। कृतं कृतघ्ने शिवमानुषाणाम्। मोघो हि धर्मश्चरितो मयायम्। मोघो हि धर्मश्चरितो मयायम्। तथैकपत्नी त्वमिदं निरर्थम्। तथैकपत्नी त्वमिदं निरर्थम्। मोघो हि धर्मश्चरितो मयायम्। मोघो हि धर्मश्चरितो मयायम्। तथैकपत्नी त्वमिदं निरर्थम्। तथैकपत्नी त्वमिदं निरर्थम्। या त्वां न पश्यामि कृशा विवर्णा। या त्वां न पश्यामि कृशा विवर्णा। हीना त्वया सङ्गमने निराशा। हीना त्वया सङ्गमने निराशा। या त्वां न पश्यामि कृशा विवर्णा। या त्वां न पश्यामि कृशा विवर्णा। हीना त्वया सङ्गमने निराशा। हीना त्वया सङ्गमने निराशा। मोघो हि धर्मश्चरितो मयायम्। तथैकपत्नी त्वमिदं निरर्थम्। या त्वां न पश्यामि कृशा विवर्णा। हीना त्वया सङ्गमने निराशा। पितुर्निदेशं नियमेन कृत्वा। पितुर्निदेशं नियमेन कृत्वा। वनानिवृत्तश्चरितव्रतश्च। वनानिवृत्तश्चरितव्रतश्च। पितुर्निदेशं नियमेन कृत्वा। पितुर्निदेशं नियमेन कृत्वा। वनानिवृत्तश्चरितव्रतश्च। वनानिवृत्तश्चरितव्रतश्च। स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः। स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः। त्वं रंस्यसे वीतभयकृतार्थः। त्वं रंस्यसे वीतभयकृतार्थः। स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः। स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः। त्वं रंस्यसे वीतभयकृतार्थः। त्वं रंस्यसे वीतभयकृतार्थः। पितुर्निदेशं नियमेन कृत्वा। वनानिवृत्तश्चरितव्रतश्च। स्त्रीभिस्तु मन्ये विपुलेक्षणाभिः। त्वं रंस्यसे वीतभयकृतार्थः। अहं तु राम त्वयि जातकामा। अहं तु राम त्वयि जातकामा। चिरं विनाशाय निबद्धभावा। चिरं विनाशाय निबद्धभावा। अहं तु राम त्वयि जातकामा। अहं तु राम त्वयि जातकामा। चिरं विनाशाय निबद्धभावा। चिरं विनाशाय निबद्धभावा। मोघं चरित्वा तपोव्रतं च। मोघं चरित्वा तपोव्रतं च। त्यक्ष्यामि दिग्जीवितमल्पभाग्या। त्यक्ष्यामि दिग्जीवितमल्पभाग्या। मोघं चरित्वा तपोव्रतं च। मोघं चरित्वा तपोव्रतं च। त्यक्ष्यामि दिग्जीवितमल्पभाग्या। त्यक्ष्यामि दिग्जीवितमल्पभाग्या। अहं तु राम त्वयि जातकामा। चिरं विनाशाय निबद्धभावा। मोघं चरित्वा तपोव्रतं च। त्यक्ष्यामि दिग्जीवितमल्पभाग्या। सा जीवितं क्षिप्रमहं त्यजेयम्। सा जीवितं क्षिप्रमहं त्यजेयम्। विषेण शस्त्रेण शितेन वापि। विषेण शस्त्रेण शितेन वापि। सा जीवितं क्षिप्रमहं त्यजेयम्। सा जीवितं क्षिप्रमहं नाहं त्यजेयम्। विषेण शस्त्रेण शितेन वापि। विषेण शस्त्रेण शितेन वापि। विषस्य दाता न हि मेऽस्ति कश्चित्। विषस्य दाता न हि मेऽस्ति कश्चित्। शस्त्रस्य वा वेश्मनि राक्षसस्य। शस्त्रस्य वा वेश्मनि राक्षसस्य। विषस्य दाता न हि मेऽस्ति कश्चित्। विषस्य दाता न हि मेऽस्ति कश्चित्। शस्त्रस्य वा वेश्मनि राक्षसस्य। शस्त्रस्य वा वेश्मनि राक्षसस्य। सा जीवितं क्षिप्रमहं त्यजेयम्। विषेण शस्त्रेण शितेन वापि। विषस्य दाता न हि मेऽस्ति कश्चित्। शस्त्रस्य वा वेश्मनि राक्षसस्य। इतीव देवी बहुधा विलप्य। इतीव देवी बहुधा विलप्य। सर्वात्मना राममनुस्मरन्ति। सर्वात्मना राममनुस्मरन्ति। इतीव देवी बहुधा विलप्य। इतीव देवी बहुधा विलप्य। सर्वात्मना राममनुस्मरन्ति। सर्वात्मना राममनुस्मरन्ति। प्रवेपमाना परिशुष्कवक्त्रा। प्रवेपमाना परिशुष्कवक्त्रा। नगोत्तमं पुष्पितमाससाद। नगोत्तमं पुष्पितमाससाद। प्रवेपमाना परिशुष्कवक्त्रा। प्रवेपमाना परिशुष्कवक्त्रा। नगोत्तमं पुष्पितमाससाद। नगोत्तमं पुष्पितमाससाद। इतीव देवी बहुधा विलप्य। सर्वात्मना राममनुस्मरन्ति। प्रवेपमाना परिशुष्कवक्त्रा। नगोत्तमं पुष्पितमाससाद। शोकाभितप्ता बहुधा विचिन्त्य। शोकाभितप्ता बहुधा विचिन्त्य। सीता तवेणोद्ग्रथनं गृहीत्वा। सीता तवेणोद्ग्रथनं गृहीत्वा। शोकाभितप्ता बहुधा विचिन्त्य। शोकाभितप्ता बहुधा विचिन्त्य। सीता तवेणोद्ग्रथनं गृहीत्वा। सीता तवेणोद्ग्रथनं गृहीत्वा। उद्वध्य वेणुद्ग्रथतेन शीघ्रम्। उद्वध्य वेणुद्ग्रथतेन शीघ्रम्। अहं गमिष्यामि यमस्य मूलम्। अहं गमिष्यामि यमस्य मूलम्। उद्वध्य वेणुद्ग्रथतेन शीघ्रम्। उद्वध्य वेणुद्ग्रथनेन शीघ्रम्। अहं गमिष्यामि यमस्य मूलम्। अहं गमिष्यामि यमस्य मूलम्। शोकाभितप्ता बहुधा विचिन्त्य। सीता तवेणुद्ग्रथनं गृहीत्वा। उद्वध्य वेणुद्ग्रथनेन शीघ्रम्। अहं गमिष्यामि यमस्य मूलम्। उपस्थिता सा मृदु सर्वगात्री। उपस्थिता सा मृदु सर्वगात्री। शाखां गृहीत्वा तनगस्य तस्य। शाखां गृहीत्वा तनगस्य तस्य। उपस्थिता सा मृदु सर्वगात्री। उपस्थिता सा मृदु सर्वगात्री। शाखां गृहीत्वा तनगस्य तस्य। शाखां गृहीत्वा तनगस्य तस्य। तस्यास्तु रामं प्रविचिन्तयन्त्या। तस्यास्तु रामं प्रविचिन्तयन्त्या। रामानुजं स्वं च कुलं शुभाङ्ग्याः। रामानुजं स्वं च कुलं शुभाङ्ग्याः। तस्यास्तु रामं प्रविचिन्तयन्त्या। तस्यास्तु रामं प्रविचिन्तयन्त्या। रामानुजं स्वं च कुलं शुभाङ्ग्याः। रामानुजं स्वं च कुलं शुभाङ्ग्याः। उपस्थिता सा मृदु सर्वगात्री। शाखां गृहीत्वा तनगस्य तस्य। तस्यास्तु रामं प्रविचिन्तयन्त्या। रामानुजं स्वं च कुलं शुभाङ्ग्याः। शोकानिमित्तानि तथा बहूनि। शोकानिमित्तानि तथा बहूनि। धैर्यार्जितानि प्रवराणि लोके। धैर्यार्जितानि प्रवराणि लोके। शोकानिमित्तानि। शोकानिमित्तानि तथा बहूनि। शोकानिमित्तानि तथा बहूनि। धैर्यार्जितानि प्रवराणि लोके। धैर्यार्जितानि प्रवराणि लोके। प्रादुर्निमित्तानि तदा बभूवुः। प्रादुर्निमित्तानि तदा बभूवुः। पुरापि सिद्ध्यानुपलक्षितानि। पुरापि सिद्धानुपलक्षितानि। प्रादुर्निमित्तानि तदा बभूवुः। प्रादुर्निमित्तानि तदा बभूवुः। पुरापि सिद्धानुपलक्षितानि। पुरापि सिद्धानुपलक्षितानि। शोकानिमित्तानि तथा बहूनि। धैर्यार्जितानि प्रवराणि लोके। प्रादुर्निमित्तानि तथा बभूवुः। पुरापि सिद्धानुपलक्षितानि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे उद्बन्धनव्यवसायो नाम अष्टाविंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय।